गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अथ पञ्चदशः सर्गः। सवीक्षमाणः तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वान् तामन्ववैक्षत। सवीक्षमाणः तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वान् तामन्ववैक्षत। सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुतोपेतां बहुभूमिगृहायुतां सर्वत्तुकुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षतां निष्पत्रशाखां विहगैः क्रियमाणामिवासकृतो विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिशितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किं सुखैश्च सुपुष्पितैः सदेशप्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तदा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः सातकुम्भनिवा केचिदग्निशिखोपमाः नीलाञ्जननिभा केचित् तत्राशोकाः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वत्र पुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायान्तु तस्यां वानरपुङ्गवः सददर्शा विदूरस्थ
स्तम्भोत्तमं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकृतसोपानं तप्तकाञ्चनमेधिकं मुष्टन्तमिव चक्षुंसि द्योतमानमिव श्रिया विमलं प्रां सुभावत्वादुल्लिखन्तमिवाम्बरं ततो मलिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशान् दीनान् निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभां पिनद्धां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससां सपङ्कामललङ्कारां विपद्मामिव पद्मिनीं पीडितां दुःखसन्ताप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशामनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां पश्यन्तीं राक्षसीगणं स्वगणेन मृगं हीनां स्वगणाभिवृतामिव नीलनागाभयावेन्या जघनं गतयैकया नीलया नीरदापाये वनराज्या महीमिव सुकार्हां दुःखसन्तप्तां व्यसनानामकोविदां तां समीक्ष विशालाक्षीमधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः क्रियमाणा तदा तेन रक्षसा कामरूपिणीम् तर्कयामास सीतेति कारणैरुपपादिभिः क्रियमाणा तदा तेन रक्षसा कामरूपिणां यदा रूपा हि दृष्टा वै तदा रूपेयमङ्गनां पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वन्तीं प्रभया देवीं सर्वावितिमिरादिशः तान्नीलकण्ठीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मदस्य रतिं यदा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीम् निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन नराजितीं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिमिव सन्दिग्धामृद्युं निपतितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव सोपसर्गां यदा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिन्निपतितामिव रामोपरोधव्यदितां रक्षोहरणकर्षिताम् अबलां मृगशाभाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणां वदनेन प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभान्नक्षत्रविशालाक्षीं
नेत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदिहे बुद्धिर्मुहुः निरीक्ष्यतु आम्नाया नामयोगेन विद्यां प्रसिदिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यदासीनां वाचमद्दान्तरङ्गतां तां समेक्ष विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्ययानि चाङ्गेषु तदा रामोऽन्वकीर्तयतु तान्याभरणजालानि शाकाशोऽभिन्यलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तदा संस्थानवन्ति च तान्वेवैतानि मन्येऽहं यानि रामोऽन्वकीर्तयतु तत्र यान्यवहीनानि तान्यहं नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं संस्तन्तद्वसनं शुभं पीतं कनकपट्टाभं सस्तन्तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदञ्चिरगृहीतद्वसनं क्लिष्टवत्तरं तदापि नूनं तद्वर्णं तदा श्रीमद्यते तरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सती यास्य मनसो न प्रणश्यति इयं सा यत्कृते रामश्चतुर्भिः परितप्यते कारुण्येन नृशंस्येन शोकेन मदनेन च स्त्रीप्रणष्टेति कारुण्यादाश्रितेत्या नृशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यदा रूपमङ्गप्रत्यङ्गसौष्ठवं रामस्य च यदा रूपं तस्येयमसिते क्षणाम् अस्या देव्या मनस्तस्मिन् तस्यश्चास्यं प्रतिष्ठितं तस्य चास्यां प्रतिष्ठितं तनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति दुष्करं कुरुते रामो ययुमां मत्तकाशिनीं विना सीता महाबाहुर्मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टपवनसम्भवः जगाम मनसा रामं प्रशंस शतं प्रभुम् एवं सीतां तदा दृष्ट्वा हृष्टपवनसम्भवः जगाम मनसा रामं प्रशंस शतं प्रभुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 15 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अद 16 सर्गः। प्रशस्युत प्रशस्तन्व्यां
प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो भवतु प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चित्तापरो भवतु समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः मन्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यब्दं क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तञ्चेयमसिते क्षणां तान् दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्येकबन्धश्च निपातितः विरादश्च हतः सङ्ख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्भरः 14 रक्षसां भीमकर्मणां निहतानि जनस्ताने शरैरग्निशिकोपमैः करश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मनाम् ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीव प्राप्तवान् लोकसत्कृतं सागरश्च मया क्रान्तः श्रीमान्नदनदीपतिः अस्या हेतोर्विशालाक्ष्या पुरी चेयन्निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् खलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढौ व्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैकीर्णा शुभैकेदारपांशुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य स्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता या परां भजते प्रीतिं वनेऽपि भवने यदा सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनामेतामनर्दा नाम भागिनी इमां तु शीलसम्पन्नां द्रष्टुमर्हति राघवः रावणेन प्रमथितां प्रपामिव पिपासितः अस्या नूनं पुनर्लाभाद् राघवत्प्रीतिमेष्यति राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणीं नैषा पश्यति राक्षस्यो नेमान्
पुष्पफलद्रुमान् एकस्तहृदयानूनं राममेवानुपश्यति भर्ता नाम परन्नार्या भूषणं भूषणादपि येषा विरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहन्न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रनिवेक्षणां सुखार्हां दुःखितां दृष्ट्वा ममाभिव्यदितं मनः क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विवृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमानां सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्नाम् अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः यमव्यपायेन च मन्दरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्धं कपिरन्ववेक्षसीतेयमित्येव निविष्टबुद्धिः संसृत्य तस्मिन्निशसादवृक्षे बलिहरीणामृषसरीस्वीं संसृत्य तस्मिन्निशसादवृक्षे बलिहरीणामृषवस्तरस्वीम् इत्येवमर्धं कपिरन्ववेक्षसीतेयमित्येव निविष्टबुद्धिः संसृत्य तस्मिन्निशसादवृक्षे बलिहरीणामृषवस्तरस्वीम्। ओम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षोडशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अध सप्तदशः सर्गः। ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम्। ततः कुमुदषण्डाभो निर्मलं निर्मलस्वयं प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम्। सा शिव्यमिव कुर्वन् सप्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः सीतैः शिशवे पवनात्मजं। सददर्श ततः सीतां पूर्णचन्द्रनिबाननां शोकभारैरिवन्यस्तां भारैर्नावमिवाम्बसीं। दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः सददर्शा विदूरस्ताद् राक्षसीर्घोरदर्शनाम्। एकाक्षीमेककर्णाञ्च कर्णप्रावरणान् तदा अकर्णां शङ्कुकर्णाञ्च मसक्तोच्छ्वासनासिकाम्। अतिकायोत्तमाङ्गीञ्च तनुदीर्घशिरोधराम्। त्वस्तकेशीं तदा केशीं केशकम्बलधारिणीं लम्बकर्मललाटाञ्च लम्बोदरपयोधरां। लम्बोष्टीं चुबुकोष्टीं च लम्बास्यां लम्बजानुकां। ह्रस्वदीर्घां तदा कुब्जां विकटां वामनां तथा करालां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननां। विवृता पिङ्गला काली क्रोधना कलहप्रिया कालायस महाशूलकूटमुद्गरधारिणीं। वराहमृगशार्दूलमहिषाजशिवामुखीः गजोष्टहयपादैश्च निखातशिरसोपराः। एकहस्ता
हस्तैकपादाश्च खरकर्णस्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तदापराः अनासा अतिनासाश्च तीर्यन्नासा विनासिकाः गजनन्निबनासाश्च ललाटोच्छ्वासनासिकाः अस्तिपादा महापादा गोपादा पादचूलिकाः अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अतिमात्रास्य नेत्राश्च दीर्घजिह्वा नखास्तदा अजामुखीर्हस्तिमुखीर्गोमुखी सुकरीमुखीः हयोष्टकरवक्त्राश्च राक्षसीर्घोरदर्शनाः सोलमुद्गरहस्ताश्च क्रोधनाकलहप्रियाः करालधूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्ते सततं पानं सदा मांससुराप्रियाः मांससोनितदिग्धाङ्गीर्मांससोनितभोजनाः ताददर्श कपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्दवन्तमुपासीना परिवार्य वनस्पतिं तस्यादस्ताच्छतां देवीं राजपुत्रीमनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमोदजां क्षीणपुण्यां च्युतां भूमौ तारान्निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां वियोदां सिंहसंवृद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां क्लिष्टरूपामसंस्पर्शादयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्तामयुक्तां राक्षसीवशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहोमिव रोहिणीं ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणाली पङ्कदिग्देव विभाति न विभाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशाभाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसां रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशाभनिवेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः ददन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिविवोत्थितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिप्रेक्षमैथिलीं हर्षजानिशोऽश्रूणिं तां दृष्ट्वा मदिरेक्षणां मुमोच हनुमां तत्र नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतो भवतु मुमोच हनुमां तत्र नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतो भवतु। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 17 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम्
अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। अद 18 सर्गः। तदा विप्रेक्षमाणस्य वनं पुष्पितपादलम् विचिन्वतश्च वैदेहीं किञ्चिच्चेषा निशा भवतु। तदा विप्रेक्षमाणस्य वनं पुष्पितपादपम् विचिन्वतश्च वैदेहीं किञ्चिच्चेषा निशा भवतु। षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्रावब्रह्मघोषां शविरात्रे ब्रह्मरक्षसाम् अदमङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुर्दशग्रीवो महाबलः। विबुध्यतु यदा कालं राक्षसेन्द्रप्रतापवान् स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत् पुरुषन्नियुक्तस्तस्याञ्च मदनेन मदोत्कटः न शतं राक्षसकामं शशाकात्मनिगूहितं स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां तान्नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदश्च विहगैर्विचित्रां परमाद्भुतां इहा मृगैश्च विविधैर्जुष्टां दृष्टिमनोहरैः वीदे सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशः सन्ततद्रुमाम् अङ्गनाशतमात्रं तु तं व्रजन्तमनुव्रजत् महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिका काञ्चनीकाश्च जगृहुस्तत्र योषितः वालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैरविभृङ्गारैर्जुह्रुः सलिलमग्रतः मण्डलाग्रान् वृषींश्चैव गृह्यान्या पृष्ठतो मयुः काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनीं दक्षिणेनैव तदा जग्राहपाणिनां राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो मयौ निद्रामदपरीताक्षो रावणस्योत्तमा स्त्रियः अनुजग्मुपतिं वीरं घनं युज्जुल्लता इव या विद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तदा घोर्नन्त्यो मदशेषेण निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः प्रयान्तं नैऋतपतिं नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रिया भार्यास्तमन्वयुः स च कामपराधीनपतिस्तासां महाबलः सीतासक्तमना बन्धो मदाञ्चितगतिर्भवौ ततः काञ्चीनिनादञ्च नूपुराणाञ्च निस्वनम् शुश्रावपरमस्त्रीणां स कपिर्मरुतात्मजः तञ्चाप्रतिमकर्माणमचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तुं ददर्श हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादवभासितां गन्धतैलावसिकाब्धिर्द्रियमानाभिरग्रतः कामदर्पमदैर्युक्तं जिह्वाताम्रयते क्षणं समक्षमिव कन्दर्पमपविद्धशरासनं
मदितामृतपेनाभमरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविपटे लीनपत्रपुष्पगणावृतः समीपमिव सङ्क्रान्तं निद्यातुमुपचक्रमे अवेक्षमाणस्तु ततो ददर्श कविकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्ति यः ताभिः परिवृतो राजा सुरोपाभिर्महायशाः तन्मृगद्विजसंगुष्टं प्रविष्टप्रमदावनम् क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः परमनारीभिस्ताराभिरिव चन्द्रमाः तं ददर्श महातेजास्तेजोवन्तं महाकपिः रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः अवप्लुतो महातेजा हनुमान् मारुतात्मजः सतताप्युग्रतेजाः सन्निर्धूतस्तस्य तेजसा पुत्रगुह्यान्तरे सक्तो हनुमान् संवृतो भवतु सतामसितकेशान्तां शुश्रोणीं संहतस्तिनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः सतामसितं केशान्तां शुश्रोणीं संहतस्तिनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टादशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अद एकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतवरारोह प्रवाते कदली यथा अच्छाद्योदरमारुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनीं दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तान्नावन्सन्नामिवार्णवे असंवृतायामासीनां धरण्यां संसितव्रतां चिन्नां प्रपतितां भूमौ शाकामिव वनस्पतेः मलमण्डनचित्राङ्गीं मण्डनार्हाममण्डितां मृणालीपङ्कदिग्देव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां वेष्टमानां तदाविष्टां पन्नगेन्द्रवधूमिव द्योप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अभूतेनापवादेन कीर्त्यन्निपतितामिव आम्नाया नामयोगेन विद्यां प्रदिशिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां
प्रज्ञामिव परीक्षीणामाशां प्रतिहतामिव आयतीमिव विध्वस्तामाज्ञां प्रतिहतामिव दीप्तामिव दिशङ्काले पूजामपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमाम् अस्तिहस्तपरामृष्टामाकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजया हीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूदपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्या महीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशान्दीनामल्पाहारां तपोधनाम् आयाचमनां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वदाय रावणः समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वदाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 19 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव।